हरि ओम श्री गुरुभ्यो नमः। भगवद गीता द्वितीयो अध्यायः श्लोकम् 24। अच्छेद्योयमदाह्योयम् अक्लेद्योशोष्य एव च अक्लेद्योशोष्य एव च नित्य सर्वगतस्थाणुः नित्य सर्वगतस्थाणुः अचलोयं सनातनः अचलोयं सनातनः अच्छेद्योयमदाह्योयम् अक्लेद्योशोष्य एव च अच्छेद्योयमदाह्योयम् अक्लेद्योशोष्य एव च नित्य सर्वगतस्थाणुः अचलोयं सनातनः नित्य सर्वगतस्थाणुः अचलोयं सनातनः अच्छेद्योयमदाह्योयम् अक्लेद्योशोष्य एव च नित्य सर्वगतस्थाणुः अचलोयं सनातनः।